ராம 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 ராம. ஸ்ரீமத் வால்மீகி ராமாயணம் சுந்தரகாண்ட பாராயணம் 62nd Sargam. Here the Hanuman is threatening the honey forest protectors. All are requested to pray for yourself, your family and the universe. Jushashtidamashargah vanabala pradakshanam danuvasa harisreshto hanuman vanarashavah avyagramanaso yuyam madhusevata vanaraha अहमावारयिष्यामि युष्मागं परिपन्दिनः श्रुत्वा हनुमतो वाक्यं हरीणां प्रवरो अङ्गदः प्रत्युवाच प्रसन्नात्मा पिबन्धु हरयो मतुः अवश्यं कृतकार्यस्य वाग्यं हनुमतो मया अकार्यमभिगर्तव्यं किमङ्गः पुनरीदृशम् अङ्गदस्य मुखाश्रुत्वा वसनं वानरर्षभाः साधु साध्विति संहृष्टा वानराः प्रत्यपूजयन् पूजयित्वा अङ्गदं सर्वे वानरा वानरर्षभं जग्मुर्मधुवनं यत्र नतिवेका इव धृतं दे प्रवृष्टा मधुवनं बालानाक्रम्य वीर्यदः अधिसर्गाच्च पडवो दृष्ट्वा श्रुत्वा च मैथिली बभुः सर्वे मधुत्तता रसवद् फलमाततुः उद्बध्य ततः सर्वे वनबालन् समागतान् ताडयन्ति स्म सदसहस्रग्धान् मधुवने तथा मधूनि तृणमात्राणि बाहुभिः परिगृह्यते बिबन्ति सहिताः सर्वे निघ्नन्ति स्म तताभरे केचित् पीत्वा अवविध्यन्ति मतूनि मधुपिङ्गलाः मधुशिष्टेन केचिच्च जग्नूराञ्जतमुद्गडाः अपरे वृक्षमूले तु शाकां गृह्य व्यवस्थितः अद्यर्धं च मदग्लानाः भर्नान्यास्तीर्यचेरते उन्मत्तभूताः प्लवका मधुबद्धञ्च हृष्टवद् क्षिपन्ति च दता अन्योन्यं स्खलन्ति च तदाभरे केचित् श्वेलां भृगुर्वन्ति केचित् कूजन्ति हृष्टलवत् हरयो मथूना मद्दाः केचित् सुब्धा महीतले कृत्वा किञ्चित् संयज्ञे केचित् कुर्वन्ति शेदरत् कृत्वा किञ्चित् वदन्यवन्ये केचित् बुध्यन्ति शेदरत् ये अभ्यत्र मधुपालाः शुभ्रेष्या ततिमुगश्यतु दे अभिधैर्वानरैर्भीमैः प्रदिशिद्दादिशोकताः जानुपिस्तु प्रकृष्टा च देवमार्गं च तर्षिताः अब्रुवन् परमोद्विग्ना गत्वा ततिमुखं वचः हनुमता दद्धवरैर्हतं मधुवनं फलात् वयं च जानीमि कृष्टा देवमार्गं च दर्शिताः ततो दधिमुखघृतो वनभस्सस्त्रवानरः हतं मधुवनं श्रुत्वा सान्त्ववायमास धान्हरिन् इहा कच्छद कच्छामो वानरान् फलदर्भितान्
बलेन वारयिष्यामो मधुभक्षयदो वयम् श्रुत्वा दधिमुगश्येतं वचनं वानरर्षभाः पुनर्वीरा मधुवनं देनैव सहिता ययुः मध्ये सैषां दधिमुगः प्रगृह्यद्धरशादरुं समभ्यादवत् वेकेन देशे सर्वे प्लवङ्कमा देशिलाः पातपाञ्चापि पर्वतां चापि वानरः गृहीत्वा अभ्यमगन् गृद्धा यत्र ते कविकुञ्जराः धे स्वामि वशनं वीरा हृदयेष्ववयज्जतद् ध्वरया यजन्धो दावन्द सालदालशिलायुताः वृक्षस्तांश दलस्तांश वानरन् फलदर्पितान् अभ्यग्रामन्स्ततो वीराः बालस्तत्र सहस्र च अतदृष्ट्वा दधिमुखं गृद्धं वानरपुङ्गवः अप्यतावन्थलेकेन हनुमत् प्रमुखास्तता तं सवृक्षं महाबाहुमाबहदन्तं महाबलम् आर्यकं प्राहरदु दत्तबाहुभ्यां कुपितो अङ्गदः मदान् दच्छन वेतैनमार्यघो अयं ममेदिशः अदैतदं निष्पिबेबाशु वेगवत् वसुताधलेः शभग्नबाहुरूपुजो विक्वलः शोणितोक्षितः मुमोहः सहसा वीरो मुहूर्तं कविकुञ्जरः ससामाश्वस्य सहसा सङ्कृन्तो राजदामुलः वानरान् वारयमास दण्डेन मधुमोहितान् स कथञ्चित् विमुक्तदैश्चैर्वानरैर्वानरश्रवः उवाच गन्धाद्यभृद्यान् स्वान् समुपागतान् एते तिष्ठन्तु गच्छामो बर्दानो यत्र वानरः सुग्रीवो विपुलग्रीवः सह रामेण तिष्ठति सर्वं सैवाङ्कते दोषं श्रावयिष्यामि पार्थिवे अमर्षीवसनं श्रुत्वा कादयिष्यति वानरान् इष्टं मधुवनं ह्येतद् शुक्रीवस्य महात्मनः पितृपैतामहं दिव्यं देवैरबीदुराशतम् स वानराणि मान् शर्वान् मधुलुब्धान् गदायुषक गादयिष्यति दण्डेन सुग्रीव सहूहृज्जनान् वध्याह्यते दुरात्मनो नृपाञ्जो परिपालिनः अमर्षप्रभवो रोषः सबलो नो भविष्यति एवमुक्त्वा ततिमुखो वनभालान् महाबलः झखाम सहसोद्भत्य वनबालैः समन्वितः निमेषान्तरमात्रेण स हि प्राद्धो वनालयः सहस्रांशु सूतादीमान् सुग्रीवो यत्र वानरः रामं च लक्ष्मणं सैव दृष्ट्वा सुग्रीवमेव च समप्रतिष्ठां जगदिमागाजात् निबबादः सन्निबध्य महावीर्यः सर्वैस्तैः परिवारिदः हरिर्दधिमुखः बालैः बालानां परमेश्वरः शद्दीनवदनोः भूत्वा कृत्वा शिरसि साञ्चलिं सुग्रीवस्य शुभौ मूर्त्ना शरणौ प्रत्यपीडयत् इति श्रीमद्रामायणे सुन्दरकाण्डे द्विषष्टितमः सर्गः. Thus, in this Srimad Valmiki Ramayanam, the sage Valmiki
clearly explained in this Sundarakanda Parayanam, 62nd Sargam, that Hanuman is threatening the honey forest protectors. All are requested to say this powerful mantra for your family and the universe. Rama Rama Jaya Raja Ram, Rama Rama Jaya Sita Ram, Rama Rama Jaya Raja Ram, Rama Rama Jaya Sita Ram, Rama Rama Jaya Raja Ram, Rama Rama Jaya Sita Ram, Rama Rama Jaya Raja Ram, Rama Rama Jaya Sita Ram. जय बोल रामचंद्र मूर्ति की जय, आंजनेय स्वामी की जय.